Nithyanandam. The following mantra tutorial is the first Anuvaka of Namakam from Rudram. It is meant to be listened to once and repeated thrice. And what is recommended is that if you can breathe in, take a deep breath and chant each 3 times with three deep breaths. Listen to it once, inhale deeply and chant it once, inhale again deeply, chant it twice, and inhale it again and chant for the third time. This will help because the Rudram chanting itself is a Kumbhaka process, and also the difficulty level of chanting and learning Rudram here will be, it's not for beginners really. If you're not familiar with learning mantra chanting, it is better if you go to the link below to learning how to chant the Sanskrit syllables. That video will help you to familiarize your voice and tongue with the Sanskrit syllables so that you can learn the mantras faster. If you can watch that video, practice the mantras with that video, and then come to learning Rudram, you'll find it that it makes it much easier to learn Rudram that way. And also, as far as reading the mantra text provided on the video here, the uppercase letter means that you need to give an intonation, meaning that you need to increase the volume of the word you're saying. For example, Om Namo Bhagavate Rudraya. The te, that part, it'll be indicated by a capital E. So in that sense, the words are laid out that way. Every capital is like that. Every double word like A, it is Aya. If it is a single word, it is Aya. And same thing goes with E, and same thing goes with U. So it's I, E or U, U. And the double capitals means the double intonation, meaning when we say Swaha A, like that, there's a double intonation there, and that will be indicated by 2 capital letters. Nithyanandam. Om Namo Bhagavate Rudraya. Om Namo Bhagavate Rudraya. Om Namo Bhagavate Rudraya. Om Namo Bhagavate Rudraya. Om Namaste Rudramanyavauto Taishave Namaha. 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 Namaste Astu Dhanvane Bahubhyamutate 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 Namaha. Yata Ishu Shivatama Shivam Bhabhuvate Danuhu. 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 Shiva Sharavyaya Tavatayano Rudramrudaya. Shiva Sharavyaya Tavatayano Rudramrudaya. Shiva Sharavyaya Tavatayano. शरव्याय तव तया नो रुद्रमृडय। या ते रुद्रशिवा तनूरघोरा पापकाशिनी। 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 तया नस्तनुवाशन्तमया गिरिशन्ताभिचाकशीः। तया नस्तनुवाशन्तमया गिरिशन्ताभिचाकशीः। तया नस्तनुवाशन्तमया गिरिशन्ताभिचाकशीः। तया नस्तनुवाशन्तमया गिरिशन्ताभिचाकशीः। यामिषुं गिरिशन्तहस्ते बिभर्षस्तवे। यामिषुं गिरिशन्तहस्ते बिभर्षस्तवे। यामिषुं गिरिशन्तहस्ते बिभर्षस्तवे। यामिषुं गिरिशन्तहस्ते बिभर्षस्तवे। शिवां गिरित्रतां कुरु माहि गुंसि पुरुषं जगत्। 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 शिवेन वचसा त्वा गिरिशाच्चावदामसि। शिवेन वचसा त्वा गिरिशाच्चावदामसि। शिवेन वचसा त्वा गिरिशाच्चावदामसि। शिवेन वचसा त्वा गिरिशाच्चावदामसि। यता नः सर्वमिज्जगदयक्ष्मगुं सुमना असत्। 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 अध्यवोचदधिवक्ता प्रथमो देव्योऽभिषक्। अध्यवोचदधिवक्ता प्रथमो देव्योऽभिषक्। अध्यवोचदधिवक्ता प्रथमो देव्योऽभिषक्। अध्यवोचदधिवक्ता प्रथमो देव्योऽभिषक्। अहिगश्च सर्वा आञ्जम्बयन् सर्वा आश्च यातु धान्यः। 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 असौ यस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः। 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 ये चेमागुं रुद्रा अभितो दिक्षु श्रुता सहस्रशो वैशागुं हेडाईमहे। ये चेमागुं रुद्रा अभितो दिक्षु श्रुता सहस्रशो वैशागुं हेडाईमहे। ये चेमागुं रुद्रा अभितो दिक्षु श्रुता सहस्रशो वैशागुं हेडाईमहे। ये चेमागुं रुद्रा अभितो दिक्षु श्रुता सहस्रशो वैशागुं हेडाईमहे। असौ यौ वसर्पति नीलग्रीवो विलोहितः। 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 उतैनं गोपा अदृशन्नदृशन्नुदहार्यः। उतैनं गोपा अदृशन्नदृशन्नुदहार्यः। उतैनं गोपा अदृशन्नदृशन्नुदहार्यः। उतैनं गोपा अदृशन्नदृशन्नुदहार्यः। उतैनं विश्वा भूतानि सदृष्टो मृडयाति नः। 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 नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे। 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 अतो ये अस्य सत्त्वा नोऽहं तेभ्योऽकरन्नमः। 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 प्रमुञ्च धन्वनस्त्वमुभयोरार्त्नियोर्जाम्। प्रमुञ्च धन्वनस्त्वमुभयोरार्त्नियोर्जाम्। प्रमुञ्च धन्वनस्त्वमुभयोरार्त्नियोर्जाम्। प्रमुञ्च धन्वनस्त्वमुभयोरार्त्नियोर्जाम्। यज्ञाश्च ते हस्त इषवः परत भगवो वप। याश्च ते हस्त इषवः परत भगवो वप। याश्च ते हस्त इषवः परत भगवो वप। याश्च ते हस्त इषवः परत भगवो वप। अवतत्यधनुस्त्वगुं सहस्राक्षसतेषु दे। अवतत्यधनुस्त्वगुं सहस्राक्षसतेषु दे। अवतत्यधनुस्त्वगुं सहस्राक्षसतेषु दे। अवतत्यधनुस्त्वगुं सहस्राक्षसतेषु दे। निशीर्यशल्यानां मुखा शिवो न सुमना भव। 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 विद्यं धनुः कपर्दिनो विशल्यो बाणवगुम् उत। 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 अनेसन्नस्ये तव आभुरस्य निसङ्गतिः। अनेसन्नस्ये तव आभुरस्य निसङ्गतिः। अनेसन्नस्ये तव आभुरस्य निसङ्गतिः। अनेसन्नस्ये तव आभुरस्य निसङ्गतिः। या ते हेतिर्मीडुष्टमहस्ते बभूव ते धनुः। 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 तयास्मान् विश्वतस्त्वमयक्ष्मय परिभुजा। तयास्मान् विश्वतस्त्वमयक्ष्मय परिभुजा। तयास्मान् विश्वतस्त्वमयक्ष्मय परिभुजा। तयास्मान् विश्वतस्त्वमयक्ष्मय परिभुजा। नमस्ते अस्त्वायुधाय नातताय धृष्णवे। नमस्ते अस्त्वायुधाय नातताय धृष्णवे। नमस्ते अस्त्वायुधाय नातताय धृष्णवे। नमस्ते अस्त्वायुधाय नातताय धृष्णवे। उभाभ्यामुत ते नमो बाहुभ्यां तव धन्वने। उभाभ्यामुत ते नमो बाहुभ्यां तवदन्वने। उभाभ्यामुत ते नमो बाहुभ्यां तवदन्वने। उभाभ्यामुत ते नमो बाहुभ्यां तवदन्वने। परितेदन्वनो हेतिरस्मान् वृणक्तु विश्वतः। परितेदन्वनो हेतिरस्मान् वृणक्तु विश्वतः। परितेदन्वनो हेतिरस्मान् वृणक्तु विश्वतः। परितेदन्वनो हेतिरस्मान् वृणक्तु विश्वतः। अतो य इषुधिस्तवारे अस्मन्निदेहितम्। अतो य इषुधिस्तवारे अस्मन्निदेहितम्। अतो य इषुधिस्तवारे अस्मन्निदेहितम्। अतो य इषुधिस्तवारे अस्मन्निदेहितम्। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय। नीलकण्ठाय मृत्युञ्जयाय नित्यानन्दाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नीलकण्ठाय मृत्युञ्जयाय नित्यानन्दाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नीलकण्ठाय मृत्युञ्जयाय नित्यानन्दाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नीलकण्ठाय मृत्युञ्जयाय नित्यानन्दाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः।